मनवः कृष्णिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभकुम्भयोर्बुधसितो मित्रे समश्चाकिरा स्थानं पश्चिमदिक्प्रजापति यमो देवो धनुष्यासन पटस्थितः शुभकृच्छ्नी रविसुतः कुर्यात् सदा मङ्गलम् मनवः कृष्णिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभः कुम्भयोर्बुधसितो मित्रे समश्चाकिरा स्थानं पश्चिमदिक्प्रजापति यमो देवो धनुष्यासन पटस्थितः शुभकृच्छ्नी रविसुतः कुर्यात् सदा मङ्गलम् मनवः कृष्णिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभः कुम्भयोर्बुधसितो मित्रे समश्चाकिरा स्थानं पश्चिमदिक्प्रजापति यमो देवो धनुष्यासन पटस्थितः शुभकृच्छ्नी रविसुतः कुर्यात् सदा मङ्गलम् मनवः कृष्णिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभः कुम्भयोर्बुधसितो मित्रे समश्चाकिरा स्थानं पश्चिमदिक्प्रजापति यमो देवो धनुष्यासन पटस्थितः शुभकृच्छ्नी रविसुतः कुर्यात् सदा मङ्गलम् मनवः कृष्णिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभः कुम्भयोर्बुधसितो मित्रे समश्चाकिरा स्थानं पश्चिमदिक्प्रजापति यमो देवो धनुष्यासन पटस्थितः शुभकृच्छ्नी रविसुतः कुर्यात् सदा मङ्गलम् मनवः कृष्णिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभः कुम्भयोर्बुधसितो मित्रे समश्चाकिरा स्थानं पश्चिमदिक्प्रजापति यमो देवो धनुष्यासन पटस्थितः शुभकृच्छ्नी रविसुतः कुर्यात् सदा मङ्गलम् मनवः कृष्णिभस्तु पश्चिममुखः सौराष्ट्रकः काश्यपः स्वामी नक्रभः कुम्भयोर्बुधसितो मित्रे समश्चाकिरा स्थानं पश्चिमदिक्प्रजापति यमो देवो धनुष्यासन पटस्थितः शुभकृच्छ्नी रविसुतः कुर्यात् सदा मङ्गलम्